नमस्काराः मित्राणि, सर्वे कथं सन्ति? अहमद्य निर्वापयामि मैगी हिप्पी नूडल्स्। संस्कृतेन वयं वक्तुं शक्नुमः दीर्घसूत्रिका। तर्हि आगच्छन्तु, कथं रूपेण अहं निर्वापयामि सर्वे पश्यन्तु। पात्रे तैलं ददामि, सामान्यं तैलम्। इतः परं ब्रोकली अस्ति, शाकपुष्पं, हरितशाकपुष्पं दत्वा एतस्य अहं भर्जनं करोमि। पूर्वे अहं हरितशाकपुष्पस्य सिक्तं कृतवती। अनन्तरम् अस्ति कार्न्, तर्हि सर्वे दातुमपि शक्नुवन्ति। दत्वा अहं भर्जनं कृतवती। अनन्तरं जलं ददामि, अर्धचषकपरिमितं जलं दातव्यं। सामान्यं लवणमपि अहं दत्तवती। इतः परम् अहं ददामि रक्तचूर्णं, मरीचिकाचूर्णं ददामि। इतः परम् अहं ददामि जीरकचूर्णं। मह्यं कटुः बहु रोचते, इत्युक्ते अहं मरीचिकाचूर्णम् अधिकं ददामि। इतः परमस्ति दीर्घसूत्रिका, तर्हि दीर्घसूत्रिकां स्थापयामि। स्थापयित्वा एतस्य मिश्रणं कृतवती। अनन्तरं दीर्घसूत्रिकायाः अन्तः भर्जनचूर्णमस्ति, स्वादिष्टचूर्णमस्ति, तत् दत्वा सम्पूर्णं मिश्रणं कृत्वा मैगी अभवत् अथवा हिप्पी नूडल्स् अभवत्। इदानीं खादामि। बहु